Hare Krishna. We are learning Srimad Bhagavatam. We are in the sixth canto, 21st verse. We will learn today. All of you repeat after me. Dvadasha द्वादश द्वादश ye ते एते विजानीमः विजानीमः धर्मं धर्मं भागवतं भागवतं भताः भटाः I'm sorry, भटाः, correct, भटाः भटाः गुह्यं गुह्यं विशुद्धं विशुद्धं दुर्बोधं दुर्बोधं यं यं ज्ञात्वा ज्ञात्वा अमृतम् अमृतम् अश्नुते। अश्नुते। चार पार्ट में डिवाइड करके सीखेंगे। द्वादशैते विजानीमः द्वादशैते विजानीमः धर्मं भागवतं भटाः धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते यं ज्ञात्वामृतम् अश्नुते। दो लाइन। द्वादशैते विजानीमः धर्मं भागवतं भटाः द्वादशैते विजानीमः भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। पूरा श्लोक। द्वादशैते विजानीमः धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। यं विशुद्धं दुर्बोधं अमृतम् अश्नुते। Let us see the meaning of both the shlokas 20 and 21. Lord Brahma, Lord Narada, Lord Shiva, the four Kumaras, Lord Kapila, the son of Devahuti, Swayambhuva Manu, Prahlada Maharaja, Janaka Maharaja, grandfather Bhishma, Bali Maharaj, Sukdev Goswami, and I myself know the real religious principle, 12 Mahajanas. My dear servants, this transcendental religious discipline principle, which is known as Bhagavata Dharma, or surrender unto the Supreme Lord and love for Him, is uncontaminated by the material modes of nature. It is very confidential and difficult for ordinary human beings to understand. But if by chance one fortunately understands it, he is immediately liberated and thus he returns home back to Godhead. Hare Krishna. So let us learn this in the tune, second part, verse number 21. Dvadashaite vijanimah द्वादशैते विजानीमः। द्वादशैते विजानीमः। द्वादशैते विजानीमः। धर्मं भागवतं भटाः। धर्मं भागवतं भटाः। धर्मं भागवतं भटाः। धर्मं भागवतं भटाः। गुह्यं विशुद्धं दुर्बोधं। गुह्यं दुर्बोधं। गुह्यं विशुद्धं दुर्बोधं। गुह्यं विशुद्धं दुर्बोधं। यं ज्ञात्वामृतम् अश्नुते। यं ज्ञात्वामृतम् अश्नुते। यं ज्ञात्वामृतम् अश्नुते। यं ज्ञात्वामृतम् अश्नुते। Two lines at a time. द्वादशैते विजानीमः धर्मं भागवतं भटाः। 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 गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। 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 पूरा श्लोक। द्वादशैते विजानीमः धर्मं भागवतं भटाः। गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। द्वादशैते विजानीमः धर्मं भागवतं भटाः। गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। One more time. द्वादशैते विजानीमः धर्मं भागवतं भटाः। गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतम् अश्नुते। द्वादशैते विजानीमः धर्मं भागवतं भटाः। विशुद्धं यं ज्ञात्वामृतम् अश्नुते। Next verse. Verse 6.3.22. एतावान् एव लोके अस्मिन् पुंसां धर्मः परः स्मृतः भक्तियोगः भगवती तत् नाम ग्रहण आदिभिः एतावान् एव लोकेऽस्मिन्। एतावान् पुंसां धर्म परस्मृतः। पुंसां धर्मः भक्ति योगो भगवति। भक्ति योगो भगवति। तन्नाम ग्रहणादिभिः। तन्नाम ग्रहणादिभिः। दो दो लाइन। एतावान् एव लोकेऽस्मिन् पुंसां धर्म परस्मृतः। एतावान् एव लोकेऽस्मिन् पुंसां धर्मः परस्मृतः। भक्ति योगो भगवति तन्नाम ग्रहणादिभिः। भक्ति योगो भगवति ग्रहणादिभिः। पुरश्लोक। एतावान् एव लोकेऽस्मिन् पुंसां धर्म परस्मृतः। भक्ति योगो भगवति तन्नाम ग्रहणादिभिः। एतावान् एव लोकेऽस्मिन् पुंसां धर्मः परस्मृतः। योगो भगवति तन्नाम ग्रहणादिभिः। ट्रांसलेशन देखेंगे। Devotional service beginning with the chanting of the holy name of the Lord is the ultimate religious principle for the living entity in human society. Let us learn line by line in the tune. एतावान् एव लोकेऽस्मिन्। एतावान् एव लोकेऽस्मिन्। एतावान् एव लोकेऽस्मिन्। एतावान् एव लोकेऽस्मिन्। पुंसां धर्म परस्मृतः। पुंसां धर्म परस्मृतः। भक्ति योगो भगवति। भक्ति योगो भगवति। भक्ति योगो भगवति। भक्ति योगो भगवति। तन्नाम ग्रहणादिभिः। तन्नाम ग्रहणादिभिः। तन्नाम ग्रहणादिभिः। तन्नाम ग्रहणादिभिः। एतावान् एव लोकेऽस्मिन् पुंसां धर्म परस्मृतः। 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 भक्ति योगो भगवति तन्नाम ग्रहणादिभिः। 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 पूरा श्लोक। एतावान् एव लोकेऽस्मिन् पुंसां धर्म परस्मृतः। भक्ति योगो भगवति तन्नाम ग्रहणादिभिः। एतावान् एव लोकेऽस्मिन् पुंसां धर्म परस्मृतः। भक्ति योगो भगवति तन्नाम ग्रहणादिभिः। One more time. एतावान् एव लोकेऽस्मिन् पुंसां धर्मपरस्मृतः भक्तियोगो भगवति तन्नाम ग्रहणादिभिः। लोकेऽस्मिन् पुंसां धर्मः परस्मृतः भक्तियोगो भगवति तन्नाम ग्रहणादिभिः। Next verse 6.3.31. तस्मात् संकीर्तनम् विष्णोः जगन्मङ्गलम् अंहसां महताम् अपि कौरव्य विद्धि ऐकांतिक निष्कृतम्। Line by line. तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम् अंहसाम् महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। दो दो लाइन। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम् तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम् महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। महतामपि कौरव्य निष्कृतम्। पूरा श्लोक। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम् महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। तस्मात् संकीर्तनं विष्णोः मङ्गलम् महतामपि कौरव्य निष्कृतम्। Sukhdev Goswami continued, My dear king, the chanting of the holy name of the Lord is able to uproot even the reactions of the greatest sins. Therefore, the chanting of the Sankirtana movement is the most auspicious activity in the entire universe. Please try to understand this so that others will take it seriously. Tune में सीखेंगे लाइन बाय लाइन। तस्मात् संकीर्तनं विष्णोः तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम् जगन्मङ्गलम् अंहसाम् महताम् अपि कौरव्य महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। विद्यैकान्तिकनिष्कृतं विद्यैकान्तिक निष्कृतम्। विद्यैकान्तिकनिष्कृतं दो दो लाइन। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम्। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलमंहसाम्। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम्। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलमंहसाम्। महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। महतामपि कौरव्य निष्कृता। महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। महतामपि कौरव्य विद्यैकान्तिकनिष्कृता। पूरा श्लोक। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम्। महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम्। महतामपि कौरव्य विद्यैकान्तिकनिष्कृतम्। One more time. तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलमंहसाम्। महताम् अपि कौरव्य विद्यैकान्तिक निष्कृतम्। तस्मात् संकीर्तनं विष्णोः जगन्मङ्गलम् अंहसाम्। महतामपि कौरव्य विद्यैकान्तिकनिष्कृतम्। Next verse. 66.14.5 King Chitraketu's lamentation. Muktanam मुक्तानाम् अपि अपि सिद्धानां सिद्धानां नारायण परायणः नारायण परायणः सुदुर्लभः सुदुर्लभः प्रशांत आत्मा प्रशांत आत्मा कोटिषु कोटिषु अपि अपि महामुने। महामुने। Line by line. मुक्तानाम् अपि सिद्धानां मुक्तानामपि सिद्धानां नारायण परायणः नारायण परायणः सुदुर्लभ प्रशांतात्मा सुदुर्लभ प्रशान्तात्मा कोटिष्वपि महामुने। कोटिष्वपि महामुने। दो दो लाइन। मुक्तानामपि सिद्धानां नारायण परायणः मुक्तानामपि सिद्धानां नारायण परायणः सुदुर्लभ प्रशांतात्मा कोटिष्वपि महामुने। दुर्लभ प्रशान्तात्मा कोटिष्वपि महामुने। पूरा श्लोक। मुक्तानामपि सिद्धानां नारायण परायणः सुदुर्लभ प्रशांतात्मा कोटिष्वपि महामुने। मुक्तानामपि सिद्धानां नारायण परायणः सुदुर्लभ प्रशान्तात्मा कोटिष्वपि महामुने। Let us see the translation. O great sage, among many millions who are liberated and perfect in knowledge of liberation, one may be a devotee of Lord Narayana or Krishna. Such devotees who are fully peaceful are extremely rare. Let us learn this in the tune. Muktanam api siddhanam Muktanam api siddhanam Narayana parayanaha Narayana parayanaha Narayana parayanaha Sudurlabha prashantatma Sudurlabha prashantatma Sudurlabha prashantatma Otishvapi mahamune Kotishvapi mahamune Kotishvapi mahamune Kotishvapi mahamune Muktanam api siddhanam Narayana parayanaha Muktanam api siddhanam Narayana parayana Muktanam api siddhanam Narayana parayanaha Muktanam api siddhanam Narayana parayanaha Sudurlabha prashantatma Kotishvapi mahamune Sudurlabha prashantatma Kotishvapi mahamune Sudurlabha prashantatma Kotishvapi mahamune Sudurlabha prashantatma Kotishvapi mahamune Muktanam api siddhanam Narayana parayanaha Sudurlabha prashantatma Kotishvapi mahamune Muktanam api siddhanam Narayana parayanaha Sudurlabha prashantatma Kotishvapi mahamune Muktanam api siddhanam Narayana parayanaha Sudurlabha prashantatma Kotishvapi mahamune Muktanam api siddhanam Narayana parayanaha Sudurlabha prashantatma Kotishvapi mahamune Next shloka. Mother Parvati curses Chitraketu. 66.17.28. Narayana Paraha Narayana Paraha Sarve Sarve Na Kutaschana Na Kutaschana Bibhyati Bibhyati Svarga Svarga Apavarga Apavarga Narakeshu Narakeshu Api Api Tulya Tulya Artha Artha Darshinaha Darshinaha Narayana Para Sarve Narayana Para Sarve Na Kutaschana Bibhyati Na Kutaschana Bibhyati Svargapavarga Narakeshu Svargapavarga Narakeshu अपि तुल्यार्थदर्शिनः। अपि तुल्यार्थदर्शिनः। दो लाइन। नारायण परा सर्वे न कुतश्चन बिभ्यति। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। स्वर्गापवर्गनरकेषु अपि तुल्यार्थदर्शिनः। पूरा श्लोक। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्गनरकेषु अपि तुल्यार्थदर्शिनः। Translation. Devotees solely engaged in the devotional service of the Supreme Personality of Godhead, Narayana, never fear any condition of life. For them, the heavenly planets, liberation, and the hellish planets are all the same. For such devotees are interested only in the service of the Lord. Let us learn this in the tune. Narayana para sarve. Narayana para sarve. Narayana para sarve. Narayana para sarve. Na kutashchana bibhyati. Na kutashchana bibhyati. Na kutashchana bibhyati. Na kutashchana bibhyati. Svargapavarga narakeshu. Svargapavarga narakeshu. Svargapavarga narakeshu. Svargapavarga narakeshu. Api tulyartha-dharshinah. Api tulyartha-dharshinah. Api tulyartha-dharshinah. दो लाइन। नारायण परा सर्वे न कुतश्चन बिभ्यति। नारायण परा सर्वे कुतश्चन बिभ्यति। नारायण परा सर्वे न कुतश्चन बिभ्यति। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। पूरा श्लोक। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। Entire shloka once more. Narayana परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। नारायण परा सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्ग नरकेषु अपि तुल्यार्थदर्शिनः। Just want to check whether this is the last verse in the sixth canto. Yes, so we have completed 6th canto. So I will revise once all the shlokas learned today. There were 5 shlokas. Yes, from here. Yes. Shloka number 21, 6th canto mein se end tak. We will revise once. All of you just listen. Dvadashaite vijanimaha dharmam bhagavatam bhataah guhyam vishuddham durbodham yam jnatvamritam ashnute. 6.3.22. Yetavan eva lokesmin pumsam dharma para smritaha bhakti yogo bhagavati tannama grahanadibihi. 6.3.31. Tasmat sankirtanam vishnoho jaganmangalam amhasam mahatam api kauravya vidyaikantika nishkritam. 6.14.5. Muktanam api siddhanam narayana parayanaha sudurlabha prashantatma kotishvapi mahamune. 6.17.28. Narayana para sarve na kutaschana bibhyati svargapavarga narakeshu apitulyartha darshinaha. Repeat after me. Hare Krishna, Hare Krishna. Hare Krishna, Hare Krishna. Krishna Krishna, Hare Hare. Krishna Krishna, Hare Hare. Hare Rama, Hare Rama. Hare Rama, Hare Rama. Rama Rama, Hare Hare. Rama Rama, Hare Hare.